भारत की सेना ने स्ट्राइक की है। जो सच है हम वही दिखाते हैं। किस तरह की चुनौतियां हमारी रेस्क्यू टीम को आ रही हैं। शूर सनसनी नहीं, भरोसा जगाते हैं। एजेंडे की दौड़, ब्रेकिंग की होड़ यहां नहीं होती। होती है तो बस देश की बात। गांव, गरीब, किसान, युवा के साथ नारी शक्ति की, भारत के हर कोने की आवाज। अभिवादये, अहमस्मि गवीश द्विवेदी। यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुख वार्ताः। प्रधानमंत्री नरेंद्र मोदी ऊर्जा क्षेत्रस्य मुख्य कार्यपालकाधिकारिभिः सह कृतवान् संवादम्। असौ उक्तवान् वैश्विकोर्जायाः अभियाचनायाः आपूर्तेः च सन्तुलने भारतस्य विशिष्टा भूमिका। मुख्य कार्यपालकाधिकारिभिः भारतस्य विकासगत्यां पूर्ण विश्वासः प्रकटितः। वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या अद्य संसदि उपस्थापयेत् आर्थिकं सर्वेक्षणं। प्रवर्तमानस्य वित्तवर्षस्य विवरणं भवेत् प्रस्तुतम्। महाराष्ट्र राज्यस्य उपमुख्यमन्त्रिणः एनसीपी इति दलस्य च नेतुः अजित पवार इत्येतस्य अन्त्येष्टिसंस्कारः अद्य बारामती इत्यत्र राजकीयसम्माननेन सह भवेत् अन्त्येष्टिसंस्कारः। अनेके प्रमुखनेतारः भवेयुः उपस्थिताः। ट्रम्प इत्यस्य ईरान देशं प्रति इतोपि एकं समाह्वानम्। असौ उक्तवान् परमाण्वस्त्रसम्बद्धां वार्तां कर्तुं शीघ्रं सहयोगं प्रदर्शयेत्, अन्यथा अग्रिमम् आक्रमणं भवेत् इतोपि घातकम्। तत्रैव ईरान देशः कठोरां प्रतिक्रियां कर्तुं कृतवान् उद्घोषम्। ऑस्ट्रेलियन ओपन इत्येतस्याः महिलैकलवर्गे उपान्त्यचक्रीयाः स्पर्धाः अद्य। प्रथमायां स्पर्धायां बेलारूस् दलस्य आर्यना सबलेंका इत्येतस्याः समक्षं यूक्रेन दलस्य एलिना स्वितोलिना इत्येषा भवेत्। तत्रैव द्वितीयायां स्पर्धायां जेसिका पेगुला एलिना रायबाकिना इत्यनयोः मिथः भवेत् स्पर्धा। प्रधानमंत्री नरेंद्र मोदी लोक कल्याण मार्ग स्थिते आवासे ऐषमः भारतोर्जा सप्ताहस्य अंतर्गतं वैश्विकोर्जा क्षेत्रस्य मुख्य कार्यपालकाधिकारिभिः समं वार्तां विहितवान्। वार्तावधौ सर्वे कार्यपालकाधिकारिणः भारतस्य विकासपथे पूर्णं विश्वासं प्रकटितवन्तः। संवादक्रमे प्रधानमंत्री समुपस्थितान् अधिकारिणः संसूचितवान् यत् भारतं विश्वस्य तृतीयार्थव्यवस्था निर्माणदिशि तीव्रगत्या अग्रेसरन् अस्ति। अथ वैश्विकोर्जायाः अभियाचनापूर्तिसन्तुलने अपि महत्त्वपूर्णां भूमिकां निभालयिष्यति। एतस्मिन् उच्चस्तरीये संवादोपवेशने 27 संख्याकाः मुख्य कार्यपालकाधिकारिणः अथ वरिष्ठाः गणमान्याः भागं गृहीतवन्तः। उपवेशने एतस्मिन् केन्द्रीयमन्त्री हरदीप सिंह पुरी इत्येषः, केन्द्रीय राज्यमन्त्री सुरेश गोपी इत्येषः अथ मन्त्रालयस्य वरिष्ठाः अधिकारिणः सम्मिलिताः अभवन्। नवदिल्लीस्थिते करियप्पा परेड ग्राउंड इत्यत्र एनसीसी कैडेट्स इत्येतेषां पथसञ्चलनपरे कार्यक्रमे प्रधानमन्त्री नरेंद्र मोदी सम्मिलितः अभवत्। राष्ट्रं प्रथमं कर्तव्यनिष्ठः युवा इत्येतस्मिन् विषयाधृतम् ऐषमः आयोजनं भव्यम् अवर्तत। एतस्मिन् अवसरे प्रधानमन्त्री नरेंद्र मोदी उक्तवान् यत् एनसीसी इत्येतत् तादृशम् आन्दोलनमस्ति यत् भारतस्य युवानः आत्मविश्वासयुतान्, अनुशासनप्रियान्, राष्ट्रं प्रति च समर्पितान् करोति इति। वर्षों में एनसीसी कैडेट्स की संख्या 14 लाख से बढ़कर 20 लाख हो चुकी है। खासकर हमारे बॉर्डर एरियाज में, कोस्टल एरियाज में
एनसीसी कैडेट की संख्या में काफी वृद्धि हुई है। मेरे युवा साथियों, एनसीसी युवाओं का मंच है और इस मंच पर अपनी विरासत को भी गौरव के साथ जिया जाता है। प्रधानमंत्री नरेंद्र मोदी ऐषमः विंग इंडिया समिट इत्याख्यं सम्मेलनं सम्बोधितवान्। तत्र हि असौ कथितवान् यत् विगते वर्षदशकान्ते भारतस्य सम्पूर्णे विमाननक्षेत्रे ऐतिहासिकं परिवर्तनं जातमस्ति। असौ अवदत् यत् इतः पूर्वं भारतं विश्वस्य तेषु देशेषु आसीत् यत्र विमानयात्रा विशिष्टा सीमयुता च आसीत्, परमद्यत्वे स्थितिः परिवर्तिता जाता। प्रधानमंत्री नरेंद्र मोदी तत्रैव उक्तवान् यत् उड्डयनक्षेत्रस्य आगामी युगः आकांक्षाभरितः भविष्यति इति। संसदः अर्थसंकल्पनासत्रस्य आरम्भः राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः अभिभाषणेन सह अभवत्। राष्ट्रपतिवर्या विगते वर्षदशके जाताः केन्द्रप्रशासनस्य उपलब्धीः देशवासिनां समक्षम् उपास्थापयत्। विकसितभारतपरं लक्ष्यं प्रति तीव्रतया अग्रेसरत्वम् अपि असौ प्रतिपादितवती। राष्ट्रपतिवर्या कृषकाणां, महिलानां, यूनाम् अथ निर्धनानां कृते विगतेषु 11 वर्षेषु प्रवर्तमानानां च सामाजिकयोजनानाम् आङ्किकीयविवरणं प्रस्तुतवती। तत्रैव असौ रक्षा विदेशनीत्यादिक्षेत्रगताः भारतस्य सफलताः अपि विज्ञापितवती। राष्ट्रपतिवर्या सिन्दूराभियानम् उद्धृत्य रक्षाक्षमतानामपि उल्लेखनं तत्र अकरोत्। एप्रिल मासस्य 2 दिनाङ्कं यावत् आयोक्ष्यमाणस्य अर्थसंकल्पनासत्रस्य प्रथमं चरणं ह्यः प्रभृति फेब्रुवरी मासस्य 13 दिनाङ्कं यावत् प्रवर्तिष्यति। प्रवर्तमाने हि संसदः अर्थसंकल्पनासत्रे वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या आर्थिकसर्वेक्षणम् अद्य उपस्थापयेत्। एतस्मिन् क्रमे असौ प्रवर्तमानस्य वित्तीयवर्षस्य आयव्ययसम्बद्धम् आङ्किकीयं विवरणं प्रस्तुतं कुर्यात्। मुख्यार्थिकपरामर्शदातुः मार्गदर्शने वित्तमन्त्रालयस्य आर्थिककार्यविभागेन एतत् सर्वेक्षणं सिद्धं कृतमस्ति इति। ह्यः पुणे जनपदे जातायां विमानदुर्घटनायां महाराष्ट्रराज्यस्य उपमुख्यमन्त्री अजित पवारः दिवङ्गतः। अजित पवार इत्येतं समेत्य आहत्य 5 जनानां निधनम् एतस्यां दुर्घटनायाम् अभवत्। एषा हि दुर्घटना तदा जाता यदा अजित पवार इत्यस्य विमानं पुणे जनपदस्य बारामती क्षेत्रे अवतीर्णमानमासीत्। सूत्राणामनुसारं विमानपट्टिकातः विमानम् अवतीर्णं जातमासीत्। विमानमेतत् मुम्बै महानगरात् प्रातः 10:08 प्रस्थितमासीत्। अथ पादोन 8 रडार इति निरीक्षणयन्त्रात् एतत् सम्पर्कच्छिन्नं जातम्। अवधानयोग्यं यत् अजित पवार इत्यसौ फेब्रुवरी मासस्य 5 दिनाङ्के राज्ये आयोक्ष्यमाणाय जनपदपरिषन्निर्वाचनप्रचाराय जनसभासम्बोधनार्थं मुम्बै महानगरात् बारामतीस्थलं गच्छति स्म। आरक्ष्याधिकारिणा संसूचितं यत् तदीयं विमानं प्रातः 10:09 दुर्घटनाग्रस्तं जातम्। घटनावधौ च विमाने 5 जनाः आरूढाः आसन्। आरक्ष्याधीक्षकः सन्दीप सिंह गिल इत्यसौ विज्ञापितवान् यत् दुर्घटनायाः अनन्तरमेव विमाने दाहः जातः। असौ विज्ञापितवान् विमाने उपविष्टाः सर्वेपि झटिति चिकित्सालयं प्रति प्रेषिताः आसन्। अद्य च तेषाम् अन्त्येष्टिसंस्कारः भवेत् इति। प्रधानमन्त्रिणं मोदिनं समेत्य देशस्य सर्वेपि नेतारः गणमान्याः च अजित पवार वर्यस्य निधने शोकं प्रकटितवन्तः। एतस्मिन्नेव क्रमे महाराष्ट्रराज्यस्य मुख्यमन्त्री देवेन्द्र फडणवीसः अपि महाराष्ट्रस्य उपमुख्यमन्त्रिणः निधने महत् दुःखम् अभिव्यक्तवान्। असौ उक्तवान् यत् अजित पवार इत्यस्य निधनेन सम्पूर्णे महाराष्ट्रे दुःखमयं वातावरणमस्ति इति। महाराष्ट्र के उपमुख्यमंत्री और जमीन से जुड़े हुए जननेता श्रीमान अजित दादा पवार, इनका एक विमान के एक्सीडेंट में बहुत ही दुखद निधन हुआ है। हम सभी के लिए इस प्रकार के जननेता को खोना
एक अपरिमित इस प्रकार की हानि है। महाराष्ट्रस्य मुख्यमंत्री एतदपि विज्ञापितवान् यत् अजित पवारवर्यः महाराष्ट्रस्य विकासे दृढतया योगदानं कुर्वन् आसीत्। तदीयम् आकस्मिकं परलोकगमनम् अत्यन्तं दुःखकरमस्ति इति। ऐसे समय उनका निकल जाना, मैं ऐसा मानता हूं कि इसके लिए हमारे पास कोई शब्द भी नहीं है और उनके परिवार पर और उनका जो बृहद परिवार है राष्ट्रवादी कांग्रेस पार्टी, उसके पदाधिकारी कार्यकर्ताओं पर ये जो दुख आया है ये सहना बहुत कठिन है। केंद्रीय विज्ञान प्रौद्योगिकी पृथ्वी विज्ञान मंत्री डॉक्टर जितेंद्र सिंह उक्तवान् यत् पर्यावरण संबद्धानां समाह्वानानां समाधाने कृत्रिम बुद्धिमत्तायाः उपयोगः महत्वपूर्णः अस्ति। नवदिल्ल्याम् आयोजिते टेक्नोलॉजी एंड इनोवेशन कॉन्क्लेव इत्येतस्मिन् कार्यक्रमे डॉक्टर जितेंद्र सिंह निरूपितवान् यत् ऋतुदशा परिवर्तन सदृशानां समाह्वानानां समाधानं केवलं कस्यापि एकस्य देशस्य कर्तव्यं न, अपितु सर्वैः देशैः मिलित्वा अस्याः समस्यायाः समाधानम् अन्वेषणीयम् इति। स्वास्थ्य मंत्रालयेन संसूचितं यत् पश्चिमबंगालराज्ये दिसंबर मासावधौ निपाह संक्रमणस्य केवलं प्रकरणद्वयमेव समक्षमागतम्। मन्त्रालयेन एतस्मिन् निपाह संक्रमणविषये जनसञ्चारमाध्यमेषु प्रसार्यमाणासु भ्रामकसूचनासु चिन्ता प्रकटिता अस्ति। स्वास्थ्य मंत्रालयस्य अनुसारं राष्ट्रियरोगनियन्त्रणकेन्द्रेण NCDC इत्यनेन उभयोः संक्रान्तयोः सम्बद्धानां 96,100 जनानां परीक्षणं कृतम्, यस्मिन् च सर्वे अपि सम्पृक्ताः निपाह संक्रमणरहिताः आप्ताः। मंत्रालयेन एतदपि विज्ञापितं यत् निपाह संक्रमणस्य एते प्रकरणे अतिरिच्य अन्यानि प्रकरणानि इतोपि समक्षं न आगतानि। स्थितेः निरन्तरम् अन्वीक्षणं क्रियमाणमस्ति। केन्द्रप्रशासनेन पश्चिमबंगालप्रशासनेन च युगपत् त्वरित सार्वजनिकस्वास्थ्योपायाः प्रवर्तिताः सन्ति, येन निपाह संक्रमणस्य प्रसारः सर्वथा बाधितः नियन्त्रितः वा स्यात् इति। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ ईरान देशं सञ्चेतितवान् अथ उक्तवान् यत् ईरान देशः परमाण्वस्त्र सम्बद्धां वार्तां कर्तुं शीघ्रं सहयोगं प्रदर्शयेत्, अन्यथा अग्रिमम् आक्रमणम् इतोपि घातकं भविष्यति। तत्रैव ईरान देशः एतस्मिन् सन्दर्भे कठोरां प्रतिक्रियां कर्तुम् उद्घोषणां विहितवान्। अस्य वर्षस्य प्रथमायां ग्रैंड स्लैम ऑस्ट्रेलियन ओपन इत्येतस्यां प्रतियोगितायाम् अद्य महिलैकलवर्गस्य उपान्त्यचक्रीया स्पर्धा जायेत। प्रथमे द्वन्द्वे आर्यना सबेलेंका इत्येतस्याः सामुख्यं यूक्रेन देशस्य एलिना स्वितोलिना इत्यनया साकं भवेत्। तत्रैव द्वितीये द्वन्द्वे संयुक्तराज्य अमेरिका देशस्य जेसिका पेगुला इत्येतस्याः सामुख्यं कजाकिस्तान देशीयया एलिना रायबाकिना इत्यनया समं भवेत् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्। भारत की सेना ने स्ट्राइक की है। जो सच है हम वही दिखाते हैं।